नमामि विघ्नेश्वरपादपङ्कजं सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः। अद्य श्री अच्युत गोत्रोत्पन्न श्री 1008 स्वामी श्री सोमेश्वरानंदस्य वार्षिक जन्मोत्सव उपलक्ष्ये श्री राधा कृष्ण देवता प्रसन्न करणार्थं श्रीमद्भागवत महापुराणस्य मूलपाठमहं करिष्ये। ॐ नमो भगवते वासुदेवाय। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेषु तेने ब्रह्महृदायादिकवे मुह्यन्ति यत्सूरया तेजो वारिमृतां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोजितकैतवत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमात्रवस्तु शिवनं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैश्वरः सद्यो हृद्यवरुध्यते अत्र कृतिभिः शुश्रूषुभिः तस्याम् निगं कल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुविभावुकाः नैमिषेऽनिमिषक्षेत्रे ऋषियाः सुमनकालया सत्रं स्वर्गाय लोकाय सहस्रसम्मासतः ता एकदा तु मुनया प्रातर्हुताग्नया सत्कृतं सूतमासीनं कार्पच्छूरितमादरा त्वया खलु पुराणानि ऋषयारुचुः त्वया खलु पुराणानि सेतिहासानि च नघ आख्यातान्यकथितानि धर्मशास्त्राणि यान्वितानि यानि वेदविदां श्रेष्ठो भगवान् वादरायण अन्ये च मुनया सूतः परावरविदो विदुः वेदत्वं सौम्यतः सर्वं तत्त्वतः तदनुगृहात् ब्रूयुश्रीदस्य शिष्यस्य गुरुवो गुहेमपता तत्र तत्राञ्जसा युष्मन् भक्ता यद्निश्चितं पुंसाम् एकान्तता श्रेय तन्नः संशयितुम् अर्हसि। प्रायेण पायुषा सभ्या कलावस्मिन् युगे जना मन्दा सुमन्दमतयो मन्दभाग्या हृदृता भूरीणि भूरि कर्माणि श्रोतव्यानि विभागशः यतः साधो अत्र सारं समुद्धृत्य मनीषया ब्रूहि न श्रद्धानां येनात्मा सम्प्रसीदति सूतजानासि भद्रं ते भगवान् सत्ततां पते देवक्यां वसुदेवस्य यातो यस्य चिकीर्षया तन्नः सुविशिष्यमाणानां रहस्यमुगानुवर्णितं यस्यावतारो भूतानां क्षेमाय च भवाय च आपन्नः संसति घोरां यज्ञां विवसौवर्णं तथा सद्यो विमुच्येत यद्विभेति संयम्भ्यं यत्पाद संश्रयः सूतं मुनया प्रश्मायनः
कामो न शृणुयाद यशः कलिकलापः तस्य कर्मनिदाराणि परिगीतानि सूरिभिः ब्रूहि न श्रद्धानानां लीलया दत्तकला अथाख्यायि हरेर्भिघ्नवतारे तथा शिवा लीला वेदता स्वयम् ईश्वरस्यात्माया वयं नो तृप्यामः वयं तु न वितृप्यामः उत्तमश्लोकविक्रमय शृणोता नाम सज्ञानं स्वादु स्वादुपदे पदे कृतवान् किल वीर्याणि सह रामेण केशवातिमत्यानि भगवान् गूढः कथमानुषः कलिमागतं माज्ञाय क्षेत्रे अस्मिन् अश्वे वयम् आसीना दीर्घसत्रेण तथायां शक्षणां हरेः त्वं न संदर्शितो धात्रा दुष्करं निस्थितिर्षितां कलिसत्वरं पुंसां कर्मधार इवार्णवम् ब्रूहि योगेश्वरे कृष्णे ब्रह्मणे धर्मवर्मणि स्वां काष्ठामधुना प्रेते धर्मः त्वं शरणं गता जय जय श्रीमद्भागवते महापुराणे प्रथमे प्रथमः श्रीनारायणार्पणमस्तु। व्यास उवाच एते सम्प्रश्नसङ्घृष्टो विप्राणां रोमहर्षिणि प्रतिपूज्य वचस्तेषां प्रावक्तुमुच्चक्रमे। सूत उवाच यं प्राव्रजन्तमनुपेतमपेति कृत्यं द्वैपायनो विहकातराजुहाव पुत्रेति तन्मयतया तर्वोऽभिनेदुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यः स्वानुभावमखिलं संसारमेकम् अध्यात्मदीपम् अतिर्तिर्षितां तमोऽन्धं संसारिणां करुणयाः पुराणोऽयं तं व्यासोन्मुक्त्यां मुनीनां नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। मना साधुपृष्टोऽहं भवद्भिर्लोकमङ्गलं यत्कृतः कृष्णसंकृष्णो येनात्मा सम्प्रसीदति सा वै पुंसां परो धर्मो यतो भक्तिर्धोक्ष्य हेतुक्या प्रतिहताय आत्मा सम्प्रसीदति। वासुदेवे भगवती भक्तियोगः प्रयोजिता जनत्याशु वैराग्यं ज्ञानं यत्तदेतुकं धर्मः सुनिष्ठितः पुंसां विश्वसेन कथासु या नोत्पादेन यजरते श्रम एव हि केवलं धर्मस्य अपवर्गस्य नार्थो अर्थाय कल्पते नार्थस्य धर्मिकान्तस्य कामो लाभाय हि स्मृता कामस्य नेन्द्रिया प्रीतिर्लाभो जीवेत यावता जीवस्य तत्त्वजिज्ञासा नार्थो यस्ते हि कर्मभिः वदन्ति तत्त्वतस्तत्त्वं यज्ञानमद्वयं ब्रह्मेति परमात्मेति भगवानिति शब्दते तश्रद्धाना मुनया ज्ञानवैराग्ययुक्तया पश्यन्त्यात्मैकात्मानं भक्त्या श्रुतिहृदया अतः कुम्भिर्द्विश्रेष्ठा वर्णाश्रमविभागसा सुनिष्ठस्य धर्मस्य संसिद्धिर्हरितोषणम् तस्मादेकेन मनसा भगवान् सत्तां प्रति श्रोतव्य कीर्तितव्यश्च ध्येयपूज्यश्च नित्यदा। यदनुध्यासिना युक्ता क्रमग्रन्थि निबन्धनं छिन्दन्ति कोविदस्तस्य को न कुर्यात् कथारतिं शुश्रूषो श्रद्धानस्य वासुदेव कथारचिस्यान्महसेवया विग्रह पुण्यतीर्थनिसेवनात् षण्मतां स्वकथां कृष्णा पुण्यश्रवणकीर्तनाय हृदयस्थो भद्राणि विघ्नोति सुरेशुताम् नष्टप्रायेषु भद्रेषु नित्यं भागवतसेवया भगवतोत्तमश्लोके भक्तिर्भक्तिनैष्टिकी तदा रजस्तमो भावा कामलोभादयश्च ये चेतयेतिर्नाभिद्धं स्थितं सत्त्वे प्रसीदति। एवं प्रसन्नमनसो भगवद्भक्तियोगतः भगवत्तत्त्वविज्ञानं मुक्सङ्गस्य जायते भिद्यन्ते हृदयाग्रन्थि छिद्यन्ते सरसंशया क्षीयन्ते चास्य कर्माणि दृष्टेवात्मनीश्वरे अतो वै कवयो नित्यं भक्तिपरमया मधु। वासुदेवे भगवते कृवन्त्यात्तं प्रसादिनीं सत्त्वरजस्तमैति प्रकृतिर्गुणास्तिर्युक्तः परापुरुषे केहा सिद्धत्ते स्थित्यादि हरि विरञ्चि हरेति संज्ञा श्रेयांसि तत्र खलु सत्त्वतनोर्नृणां स्युः। पार्थिवाधारणं धूमा तस्मादग्निश्रेयमया तमसस्तुर्जस्तस्मात् सत्त्वं यद्ब्रह्मदर्शनं भेजिरे मुनियो थाग्रे भगवन्तं धूक्षितं सत्त्वं विशुद्धं क्षेमाय कल्पन्ते येन तानिह मुमुक्षुवो भूरूपान् हित्वा भूपतिनत नारायणकलाशान्ता भजन्ते सुवेवा रजस्तमं प्रकृतया शमशीला भजन्ति वै। पितृभूतप्रदेशादीन श्रियैश्वर्यप्रदेप्स्वा वासुदेव परा वेदा वासुदेव परा मुखा वासुदेव परा योगा वासुदेव
परा क्रिया वासुदेव परम ज्ञानम वासुदेव परम तपा वासुदेव परो धर्मो वासुदेव परा गति साय वेदम ससव जागरे भगवान आत्माया ससद्रूपया च सद्गुणमया गुणो विभु तया विनस्तेषु गुणेषु गुणवानिवा अन्तात् प्रविष्टया भाति विज्ञानेन्द्रियंबिता यथा वैतो वह्निदारेषु योनिषु नाने भाति विश्वात्मा भूतेषु च तथा पुमान् असो गुणमेर्भावे भूतशुष्मेन्द्र आत्मभि स्वनिर्मितेषु निर्विष्टो भूते भूतेषु तद्गुणान् भावतेषु सत्त्वेन लोकान् वैलोकभावना लीलावतारमूर्तौ देवत्रयंरादिषु जय जय श्री भागवते महापुराणे प्रथमे द्वितीयः श्रीनारायणार्पणमस्तु सूतुवाच जगृहे पौरुषं रूपं भगवान् महदादिवे सम्भूत षोडश कलमादौ लोकशिश्रीक्षया यस्यां प्रशिष्यानस्य योग निद्रां वितन्वतः नाभिहृदयाम्बुजासीद ब्रह्मां विश्वसृजां पतिं यस्यावं संस्थाने कल्पितो लोकविस्तरः तद्वै भगवतो रूपं विशुद्धं सत्तमोदितं पश्यन्तो रूपमदप्रचक्षुषा सहस्रपादोर्भुजाननाद्भुतं सहस्रमूर्धश्रवणाक्षिनाशिकं सहस्रमौल्याम्बरकुण्डलोलसत् एतन्नावताराणां निदानं विजमव्ययः यस्यांशेन सृज्यन्ते देवत्रिङ्गरादया सैव प्रथमो देवा कुमारं सर्वमासराच चाभूषणं ब्रह्म ब्रह्मचर्यं खण्डितम् द्वितीयं तु भवायस्य रसातलगतामहिम् उदरिष्यन्नुपादत् यज्ञेशासो परं वपु तृतीयां ऋषिसर्गं च देवऋषितमुपेत्य सा तन्त्रं सत्त्वमाचष्टनिष्कर्म्य कर्मिणां यतां सूर्य धर्मकला सर्गे नरनारायणामृति भूत्वात्मशमोपेतम् अक्रोधदुश्चरं कृताय पंचमे कपिलो नाम सिद्धेशा कालविप्लुतं प्रोवाचा सुरे सांख्यं तत्त्वग्राम विनिर्णयम् षष्ठे अत्रिर्पत्यत्वमृता प्राप्तं सूया अनवीक्षिकिमदर्काय प्रह्लादादिभिरुचिवां ततः सप्तमा पुत्र्यां रुचि जगो भजायता सा यामादे सुर्णेर्पाय स्वयं भुवाङ्कनम् अष्टमे मेरुदेव्यं तु नाभेर्जातुरुक्रमा दर्शनवक्धीराणां सर्वाश्रम नमस्कृतं ऋषिभिर्याचितोर्भिर्नमः पार्थिवं दुग्धे मामोषधिर्विप्रास्तेनायं सवस्तमा रूपं सजगृहे मातस्यं चाक्षिषोदधि सम्प्लवे नाभ्यारोपमहिमयाल्पाय वैवस्वतं मनो सुरासुराणामुदधीमथन्तां मुदराञ्चलां ददरे कवचरूपेण पृष्ठे काविश्वेभिः धानवन्त्रं द्वादशमं त्रयोदशमेव च आपायसदानन्या मोहिन्या मोहिनश्रिया चतुर्दशं नारसिंहं बिभ्रदैत्येन्द्रमूर्जितं ददार कर्जवक्षैर्कां कट्यद्विधां पञ्चदशं वामनकं कृत्वा गाद्धरं बले पदत्रयं याचमानः प्रत्यादित सुश्रीविष्टपम् अवतारे षोडशमे पश्यन् ब्रह्मद्रोहो निपात्रे सत्कृत्वा कुपितो निर्विहत्रां करोमहि तथा सप्तसे जाता सत्यवत्यां पराशरा चक्रे वेतरो शाखा दृष्टा पुंसोपमेधसा नरदेवत्वमापन्नं सुरकार्य चिकीर्ष्या समुद्र निग्रहादीनि चक्रे वीर्यान्विता परम् एकोनविंशतितमे वृष्णिषु प्राप्य जन्मनि रामकृष्णावती भो भगवान् हरभरं तथा कलौ सम्प्रवृत्ते सम्मोहाय सुरदिशां बुद्धो नाम्ना जनसता कीकटेषु भविष्यति यथासो युगसन्ध्यायां दस्यु प्रायसुरासु जनिता विष्णु यशो नाम्ना कल्किर्जगत्पति अवतारः संख्यया हरे सन्तनिधे द्विजा यथा विलासिना तुल्या सरसासु सहस्रसा ऋषयो मनो देवा मनुपुत्रा महोत्सा कला सर्वे हरेरेव स प्रजापतयस्तायते चांस्कला पुंसा कृष्णस्तु भगवान् स्वयं इंद्रारी व्याकुलं लोकं मृडयन्ति युगे युगे जनभूयं भगवतो याय तत्प्रयत्नं नरान् सायं प्रातर्गणं भक्त्या दुःखग्रामार्गमुच्यते तद्रूपं भगवतो रूपस्य चिदात्मना माया गुणैर्विरचितं महदाधिवीरात्मनि यथा नवसि मेघो वरेणो पार्थिवेनले एवं दृष्टिदृश्यतुम् आरोपितं बुद्धिभिः अतः परं यद्व्यक्तं गूढगुणविहितं
विदितम् अदृष्टसुतवस्तुत्वा स्वाजीवो यत्पुनर्भवा यत्रे मे संसद्रूपे प्रतिषिद्धेषु संविदा विद्यात्मिकृतेति तद्ब्रह्मदर्शनम् यद् एषा परता देवी माया वैशारदीमती सम्पन्नेवेति विदुर्महिम्नि स्वयं हीयते एवं जन्मानि कर्माणि अकर्तृजनस्य च वर्ण्यन्ते स्म कवयो वेदभूयानि हृत्पतेः स वा इदमेषु मोघलीलासुज एतवत्ततेन संजते अस्मिन् भूतेषु च अन्तरितात्मतन्त्र षड्वर्गिकं जिगतिशर्वेषा न चास्य कश्चित् गुणेन धातुर्वेति जानतो मुनिषूति नामानि रूपाणि मनोवचोभिः सन्तनवतो नटचर्यामि वाक्यं सवेद धातु परमिं परस्य दन्तवीरस्य अर्थान्तपाणेयो माया सन्तत्यानुवृत्त्या भजेत तत्पादसरोजगन्धम् अथेह धन्या भगवन्ते इत्थं वासुदेवे त्रिलोकनाथे कुर्वन्ति सर्वात्मकात्मभावं न यत्र भूया परिवर्तोग्रह इदं भागवतं नाम पुराणं ब्रह्मसंहितमुत्तमश्लोकचरितं चकार भगवान् श्रीनि श्रेष्ठाय लोकस्य धन्यं सस्वनं नः तदिदं ग्राहयामास सुकुमारं बताम्बरं सर्ववेदितिहासानां सारं सारं समुद्रितं स तु संश्रावयामास महाराजं परीक्षितम् प्रायोपदिष्टं गंगायां परितं परमशिवे कृष्णे सुधामं पुरते धर्मज्ञानादिदेशः कलो नष्टदिशामेष पुराणकोदनोदिता तत्र कीर्तनो विप्रा विपर्शे भूरितेजसा अहं चाधैर्यं तत् निविष्ट तदनु सोऽहं वै श्राविष्यामि यथाधीतं यथामति जय जय श्रीमद्भागवते महापुराणे प्रथमे द्वितीयः श्रीनारायणार्पणमस्तु व्यासुवाच इति ब्रुवाणं संस्तूय मुनीनां दीर्घसत्रिणां वृद्धः कुलपति सूतं ब्रह्मचा शौनको ब्रवीत् शौनकुवाच सुसूत महाभागवतनवताम्बरा कथां भागवतीं पुण्यां यदाह भगवान् शुकः कस्मिन् युगे प्रवृत्तेयं स्थाने वाक्येन हेतुना तथा संचोदिता कृष्ण कृतवान् संहितामणि तस्य पुत्रो महायोगी समुद्रिर्विकल्पकाय एकान्तमतिरन्यत्र गूढो मूढीवेते दृष्टां यातं ऋष्यात्मनगरं देव्यो हर्या परिधनुर्नस्तस्य चित्रम् तद्वीक्ष्य पृच्छति पुनर्जदूतवास्ति श्रीपुंविधा न तु सुतस्य विवर्तदेष्टे कथमालक्षिता पौरे सम्प्राप्त पुरुषाङ्गलानुन्मत्तमुप जडवत् विचरण विदसावे कथं सा पाण्डवेयस राजर्षिमुनिना सह संभादसम्भूतात् यत्रेषा सा प्रतिश्रुति स गोदोहनमात्रं हि गृहेषु गृहमेघिनाम् अवेक्ष्यते महाभाग तीर्थि पूर्वस्ताश्रमम् अभिमन्युसुतं सुत प्राहुर्भागवतोत्तमम् तस्य जन्माश्चर्यं कर्माणि च गृहीण स सम्राट् कस्यवा हेतो पाण्डुनामानुवर्धना प्रायोपविष्टो गङ्गायामनादृत्याभिराश्रियं नमन्ति यत्पादरिकेतमात्मनः शिवाय हानियधनानि शत्रुवा कथं स वीरा श्रीमङ्गलोस्तजां निवेशतो सृष्टमहो सासुभिः शिवाय लोकस्य भवाय भूते यौत्तम श्लोकपरायणा जना जीवन्ति नात्मार्थमसौ पराश्रयं मोचननिवृत्ते कुतः कलेवरम् तत्सर्वरसमाचक्षुः पृष्ठो यदि किञ्चन मन्ये त्वाभिषये वाचां स्नातुमन्यत्र छन्दसा सूतुवाच द्वापरे सम्प्राप्ते तृतीये युगपरे जाता पराशरा योगी वासव्यां कलया हरे स कदाचित् सरस्वत्या उपस्वेश्य जलं शुचि विविक्तदेशे आसीन उदितेर्विमण्डले परावरके स ऋषिकालेनादग्धरं सा योगधर्मवितैकरं प्राप्तं भुवि युगे युगे भौतिकानां च भावानां शक्तिरासं च तत्कृतं शब्दानि सत्त्वानां दुर्मेघानां सिताजुषा ध्रुवराज्यानां वीक्ष्य मुनिर्दिव्येन चक्षुषा सर्ववर्णाश्रमाणामयोदध्यो हितमोघदृक् चातुर्होत्रं कर्मशुद्धं प्रजानां वीक्ष्य वेदिकं वेदधाति यज्ञसन्तत्तैः वेदमेकं चतुर्विधं ऋग्यजुर्सामथर्वाख्या वेदश्चत्वारोद्धृता इतिहासपुराणं च पञ्चमो वेदोच्यते तत्र ऋग्वेदधरा कैलास साङ्गो यमिनी कवि वैशम्पायन एवेको निष्णातो निष्णान्तः अथर्वाङ्गिरसमासीत सुनन्तुर्दारुणो मुनि
इतिहासपुराणानां पितामहेरो महर्षिणा ताएव ऋषियो वेद स्वंसं रसनेकधा शिष्ये प्रशिष्ये तशिष्ये वेदास्ते शाखिनो भवन् ताएव वेदाद्विमेघैर्धारयन्ते पुरुषे यथा एवं चकार भगवान् व्यासः कृपवत्सलाय श्रीसुतबन्धूनां त्रयीनः श्रुतिगोचराकरं श्रेयसि मूढानां सैवं भवेद्यः इति भारतमाख्यानं कृपया मुनिना कृतम् एवं प्रवृत्तस्य सदा भूतानां श्रेयसिद्धिः सर्वात्मकेनापि यदा नातुष्यत् हृदयं ततः नापि प्रसीदधिया सरस्वत्या तटे शुचो वितर्केन विवक्तस्था इदं प्रोवाच धर्मिता धृतवती निहिमया छन्दांसि गुरुवर्णया मानिता निर्विलीकेन गृहीतं चानुशासनम् भारतव्यापदेशेन मान्नाय अर्थश्च दर्शिता दृश्यते यत्र धर्मादि श्रीसूत्रादिविरक्ता तथापि वर्तमे देव आत्मा चैवात्मा विभो सम्पन्नी वा भाति ब्रह्मवर्चसत्त्वा किं भगवता धर्म नाप्राय निरूपिता प्रिया परमहंसानां तैव चिता प्रिया तस्यैवं खिलमात्मानं मन्यमानस्य खिद्यता कृष्णस्य नारदोऽभ्यगादाश्रमं प्रागुदार्थं तमभिज्ञाय सहसा प्रत्युतायागतं मुनिं पूजयामास विधिवत् नारदं सत्पूजितम् ॐ नमो भगवते वासुदेवाय श्रीनारायणार्पणमस्तु सूतुवाच अथ तं सुखमासीनमुपासीनं बृहस्रवा देवर्षि प्रातिकृषि वीणापाणिसमन्विवा नारदोवाच पराशय महाभाग भक्तकथितात्मा परितुष्यति शारीर आत्मा मानसे वादिवासितं सुसम्पन्नम् अपि ते महदार्थं कृतवान् भारतं यस्तु सर्वार्थपरिगृहीतं जिज्ञासितमधीतं च जप्तब्रह्म सनातनम् अथापि शोचस्य आत्मानं कृतार्थ एव प्रभो व्यासुवाच अस्ते मुने सर्वमिदं व्यक्तं तथापि नात्मा परितुष्यति मे तन्मूलविवर्तमगाधबोधं पृच्छामि हेत्वात्मं भवात्मभूतं स वै भवं वेद समस्तभूयमुपासतो यत्पुरुषः पुराणापरामरेषु मनसेन विश्वं सृजत्य वर्तते गुणैरसङ्गः त्वां प्रयत्ननरकैव तिरोति मन्तश्चरो वायुरात्मसाक्षी परावरे ब्रह्मणि धर्मतो कृते सनातस्य मे निर्मलं चक्षुर्नारदोवाच भक्तानुदिप्रायं यशो भगवतो मलं येन वासो न तुष्येत मन्ये तद्दर्शनमखिलं यथा धर्मादयश्चार्थं मुनिवर्यानुकीर्तिता तथा न वासुदेवस्य महिमा अनुवर्णिता न यद्वचश्चित्रपदं हरेर्यशो जगत्पवित्रं परगृणीति तर्हि तदवायसं तीर्थमशन्ति मानसा न यत्र हंसा निर्वन्तु शिक्षया तदवागविसर्वजन्तागविप्रो यस्मिन् प्रतिश्लोकबद्धवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि यन् शृण्वन्ति गायन्ति गृह्णन्ति साधवा नैष्कर्म प्रचितभावभर्जितं न शोभते ज्ञानमनं निरञ्जनं तथा पुनः शश्रुभद्रमीश्वरेण तर्पितं कर्मजितं प्रकारणम् अथो महाभागवान् मूर्तिका शुचि सर्वासत्कर्तो धृतवता उरुक्रमस्याखिलबन्धमुक्ते समाधिनानुस्मृतद्विचेष्टितं ततोऽन्यथा किञ्चित् विवीक्षिता पृथिवीदृशस्तत्कृतरूपनामभिः न कुत्रचित् क्वापि च दुःस्थितामतिर्लभेत वाताहतनोरिवास्पदं विभुत्सितं धर्मकृतेनुशासितः स्वभावरक्तस्य महान्तिक्रमम् यद्वाक्यतो धर्मतीतरस्थितो न मन्यते तस्य निवारणं गुणं चक्षुषस्यार्हति वेदितं विवोर्णन्तपारस्य निवृत्तितः सुखं प्रवर्तमानस्य गुणैर्णातुनस्ततो भवान् दर्श्य चेष्टितं विवो त्यक्त्वा स्वधर्मचरणाम्बुजं हरे भजन पक्वोत्पते ततो यदि यत्र क्वा वा भद्रं भूतमुष्य किं को वात् आत्मभजतां स्वधर्मतां तस्यैव हेतुप्रयतेत कोविदो न लभ्यते यद्भ्रमतां परिधाम् तल्लभ्यते दुःखप्रदान्यतः सुखं कालेन सर्वत्र गम्भीरहंसा नैवै जनो जातु कथञ्चनामृतेन मुकन्दसेव्यन्नवदङ्गसंसितं स्मरणमतङ्गां मुकुन्दाङ्ग्रेयपुमोहनं पुनर्विहातुमिच्छेन्न रसग्रहो यतः इदं स विश्वं भगवान् विहितो यतो जुगस्थानिबोधसम्भवः तद्धि स्वयं वेदभवास्तथापि वै प्रदेशमात्रं भक्त्या प्रदर्शितं त्वामात्मात्मानं वै मोहदृक्परस्य पुंसः परमात्मने कलाम् अजं प्रजातं जगतः शिवाय महानुभावा देहो धिगण्यताम् इदं हि पुंसः
तपसा श्रुतस्य वा सृष्टस्य सुप्तस्य च बुद्धिदत्यो विचितार्था कविभिर्निरूपितो यदुत्तम श्लोकगुणानुवर्णनम् अहं पुरातीत भवे भवमुने दास्यास्तुकस्याश्च वेदवादिनां निरूपितो बालके वियोगिनां शुश्रूषणे प्रवृत्ति निर्विवीक्षितां प्रेमयापेत किलाचार्य अर्भके दान्ते धृत क्रीडन केनुवर्तिनी चक्रु कृपां यद्यपि तुल्यदर्शिना शुश्रूष्यमाणे मुनेऽल्पभाषिणी उच्छिष्टलेपानुमोदितोदये सर्वतस्म भुञ्जतल्पास्तिकिल्विषा एवं प्रवृत्तस्य विशुद्धचेतसा तद्धर्मेवात्मरुचि प्रजायते तत्रावहं कृष्णकथां प्रगायतां मनुगृहीणामि शृण्वन् मनोहरं दासश्रद्धयामेन पदं विश्वमता प्रिय सर्वस्याङ्गममां भवदरुचि तस्मिन् तदा लब्धरुचिर्महामने प्रिय सर्वस्याखिल तामतिर्ममां यथा याहमेतत् सत्सत्समाया पश्य महि ब्रह्मणि कल्पितं परे एथं श्रुतप्राविककाव्यताहरिर्विषण्णतो मे विश्वं यशोमलं संकीर्त्यमानं मुनिभिः महात्मभिः भक्तिप्रवृत्तात्मरजस्तमोपः तस्यैवमेव रक्तस्य प्रसृतस्य तेन सहस्रधनादस्य बालस्य दान्तस्य अनुचरस्य च ज्ञानं भूयतं यत्तद् साक्षात् भगवतोदितम् आनववोचं गमिष्यन्तः कृपया दीनवत्सला येने वाहं भगवतो वासुदेवस्य वेदसा मायानुभावं येन गच्छन्ति तत्परम् एतत् संसूचितं ब्रह्मत्रापत्रयचिकित्सितं यदीश्वरे भगवते कर्म ब्रह्मणि भावितं आमेयो यश्च भूतानां जायते येन सुकृतः तदेव हयमियं द्रव्यं न पुनाति चिकित्सितम् एवं नृणां क्रियायोगा सर्वे संस्कृति हेतवा कायवात्मविनाशाय कल्पन्ते कल्पिता परे यदत्र क्रियते कर्म भगवत्परितोषणं ज्ञानं यत्तद्धीनमिहि भक्तियोगसमन्वितं कुर्वाण कर्माणि भगवान् शिक्ष्यास्कृत गृह्णन्ति गुणनामानि कृष्णस्य अनुसरन्ति च ॐ नमो भगवते तुभ्यं वासुदेवाय धीमहि प्रद्युम्नाय अनिरुद्धाय नमः संकर्षणाय च इति मूर्त्याभिधानेन मन्त्रमूर्तिकं यजेत यज्ञपुरुषं स सम्यक् दर्शनपुमान् इमं स निगमं ब्रह्मवेद्यामनुष्ठितं आधारमे ज्ञानमैश्वर्य स्वस्मिन् भावं च केशव तमप्यदभ्रच्युतविश्रुतं विभव समाप्यतेयेनमिदां विभूषितम् आख्याय दुःखिर्मुहुरर्जितात्मनां संक्लेशनिर्वाणमिषन्ति नान्यथा ॐ नमो भगवते वासुदेवाय श्रीबालकृष्णार्पणमस्तु सूत उवाच एवं निशम्य भगवान् देवर्षि जन्म कर्म च भूयः प्रप्रच्छतं ब्रह्मन् व्यासात् सत्यवतीसुता व्यासुवाच भिक्षुभिर्विप्रवसिते विज्ञानदृष्टिभिस्तव वर्तमानो वेयसादे तथा किं करोति भवान् स्वयं भवकया वृत्या वर्ततं ते परं वया कथं चेन्मत्सराक्षि काले प्राप्ते कलेवरं प्राकल्पविषयामेतां स्मृतिं ते सुरसत्तमा न हे शिवधत्कालस् एष सर्वनिराकृतिः नारायणोवाच भिक्षुभिर्विप्रवसिते विज्ञानधेष्टिभिर्ममां वर्तमानो वेयसादे तत एतत्कारशम् एकात्मजा मे जन्नि जोयेषि मूढा च किङ्करी मया तुञ्जे नन्यगतो चक्रे स्नेहानुबन्धनं सा स्वतन्त्रेण कल्पासि योगक्षेमं वेचति ईशस्य हि वशे लोको योषादारुणी यथा अहं च तद्ब्रह्मपुरे उक्षिमा तद्वेक्ष्या दीर्घेशकालव्युत्पन्नो बालका पञ्चहायनाम् एकदा निर्गतां गेहां गुह्यन्ति निशिङ्गां पथि सर्पो दशपदा स्पृष्टः कृपणः कालचोरितः तदा तदहमीशस्य भक्तानां संभिप्स्तां ब्रह्मण्यमाना प्रातिष्ठं दिशमुत्तरां सफीताञ्जनपदास्तत्र प्रोग्रामं प्रजाकरान् खेटखर्वटवाटिश्च पराण्यापुगनानि च चित्रधातुविचित्रादीनिव भगनभुजद्रुमं जलाशया शिवजलानलिनी सुरसेविता चित्रसुरेपत्रथे भीमृद भ्रमरश्रिया नारायणसरस्तं पुष्टिचिगवरम् एकेवापि यातोऽहं द्राक्षं विपुलं महत् घोरं प्रतिभयाकारं व्यालो लोकशिवाजिरं प्रैश्रान्तेन्द्रियात्माहं त्रिप्रीतो बुभुक्षिता स्नात्वा पीत्वा हृदयनद्यापस्पृष्टो गताश्रमा तस्मिन् निर्मुनिजेरण्ये पिप्पलोपस्थितात्मनात्मनात्मनात्मस्थं यथा श्रुतं चिन्तयन् ध्यायतः चरणाम्भोज भावनिर्यचेष्टां
तस्य हृदयासीन्वेषणे हरि प्रेमातिभनिर्भिन्न पुलकाङ्गोति निवृतानन्द संप्लवेलीनो नापश्यमुभयं मुने रूपं भगवतो यत्तन्मना कान्तसुचापहं पश्यन् सहस्रोतस्ते वैक्लव्याद्रुमनायवन् देदृक्षुतदहं भूया प्रणिधाय मनोहृदि वीक्ष्यमाणोऽपि नापश्यमां तृप्तिवातुराय एवं यतन्तं निमामाह गोचरो गिरां गम्भीरसुलक्षणया वाचा शुचा प्रशमन्यवन् हन्तस्मिन् जन्मनि भवान् मां द्रष्टुं विहरति विपकृतशायां दुर्दशोऽहं तु योगिनां साकृतदर्शितं रूपं एतत् कामाय तेन मत्कामशनके साधु सर्वान् मुञ्चते ऋष्यान् ससेव्या दीर्घ्यते याता मयि दृढामति हेत्वावद्यमं लोकं गन्तामज्जन्तांसि मतिर्मयि निबद्धेऽहं विपद्येत् करिचित् प्रजा सर्गनिरोधेऽपि स्मृतिश्च मदनुगृह्यात् एतावदुक्तोऽग्ररामं तन्मे यद्भूतं नभो लिङ्गमलिङ्गमीश्वरम् अहं च तस्मै महतां मीयसे श्रीष्णां नामं विद्धेन पिताः नामानन्तस्य तत्र पठन् भूयानि भद्राणि कृतानि च समङ्गां पर अट्टतुष्टमनागतस्प्रिया कालप्रदक्षिण विमदो विमत्सरा एवं कृष्णवतिर्ब्रह्मणासक्तस्यामलात्मना कालाप्रादुर्भूतकाले विद्युत्सौदामिनी यथा प्रयुज्यमाने महिलां शुद्धां भागवतीं कर्मरवदकर्मनिर्माणं व्यापतत्पाञ्चभक्तिका कल्पान्तरिदमादाय श्यानेभ्यः सुगन्धतः शेषैशोर्मुः प्राणं विविशयन्तरहं विभो सहस्रयुगपर्यन्त्युत्थायैरक्षुरक्षितां प्राणेभ्योऽहं च जग्गिरे अन्तर्बहिः च लोकाश्रयप्रयभिस्कन्दितवृताय अनुगृहान् महाविष्णोर्विधातगति क्वचिन् देवदत्तामिमां वीणां ब्रह्मा स्वविभूषिताम् मूर्छित्वा हरिकथां गायमानश्चराम्यहं प्रगायता सूर्याणि तीर्थपात्रियस्रवा आहूतिर्मे शीघ्रं दर्शनं जाति चेसि एतद्ध्यातुर्चित्तानां मात्रा स्पर्शेच्छयामुः भव सिन्धुप्रभो दृष्टो हरिचर्यानुवर्णं यमादिभिर्योगपथे कामलोभहतो मुहुः कन्दसेवया यद्वद्रात्मधानशाम्यति सर्वत्र विद्माख्यातं यत्कृष्टोऽहं त्वयानुगा जलकर्मरहस्यमे भक्ताश्चान्तमोऽश्रुम् सूत उवाच एवं सम्भाष्य भगवान् नारदो वासुदेवसुतं आमन्त्र्य वीणावरणेन ययो यदृच्छको मुनिः अहो देवर्षिधन्येयं यत्कीर्तिशार्कधर्मणा गायन्मादेन धमतन्त्रैरमृत्यातुरं जगन् ॐ नमो भगवते वासुदेवाय श्रीनारायणार्पणमस्तु शौनकुवाच निर्गते नारदे सूत भगवान् बादरायण श्रुत्वास्तद्भिप्रेतं तदा किं करोति सूतुवाच ब्रह्मनद्यां संस्कृत्याम् आश्रमा पश्चिमेतटे शम्यप्रासिति प्रोक्तः ऋषीणां सत्रवर्धनाय तस्मिन् स्वाश्रमे व्यासो बद्रिः खण्डमण्डिते आसीनोपस्पृश्य परिणिदध्यो मनः स्वयं भक्तियोगेन मनसि सम्यक् प्रणीते मले आपश्यन् पुरुषं पूर्वं मायं च तत्पाश्रयं यया सम्मोहितो जीवो आत्मानं त्रिगुणात्मकं परोऽपि मन्त्रेणार्थं तत्कृतं च विपद्यते अनर्थोपशमं साक्षात् भक्तियोगमधुक्षिजे लोकस्य जानतो विद्वान् चक्रे सत्त्वसंहितां यस्यां वै श्रियमणयां कृष्णे परमपुरुषे भक्तिरुत्पद्यते पुंसः शोकमोहजरापः सा संहितां भगवतीं कृत्वानुब्रह्मचातुर्यं शुकं अध्यापयामास निवृत्तिनिरतं मुनिः शौनकोवाच सा वै निवृत्तिनिरतः सर्वत्रोपेक्षको मुनिः कस्य वा बृहतीमेतामात्मारामं सम्भसत सूतुवाच आत्मारामश्च मुनियो निर्ग्रन्थः परिक्रमे कृवन्तः हेतुजीभक्तिमित्थं भूतगुणो हरिः हरेर्गुणाश्रितमतिर्भगवान् बादरायणिः अध्यगान् महदाख्यानं नित्यं विष्णुजनप्रिया प्रेक्षितोऽतिरादिश्री जनं कर्म विलापनं संस्थां च पाण्डुपुत्राणां दक्षे कृष्णकथोदयम् यदा मृगे कौरवसृञ्जयानां वीरेश्वतो वीरगतिं गतेषु वृकोदराविद्गधामर्षा भग्नो रुद्रण्डे धृतराष्ट्रपुत्रे
भर्तु प्रियं द्रोणमिति सम्पश्यन् कृष्णसुतानां सपतां शिरांसि पाहरप्रियमेव तस्य जुगुप्सितं कर्म विगर्हयन्ति माता शिशूनां निधनं सुतानां निशम्य घोरं परितप्यमाना तदा रुदद्बाष्पकुलाकुलाक्षी तां सान्त्वयन्नाः करेटमाले तदा शुचस्ते प्रव्रजामि भद्रे यद्ब्रह्मबन्धो शिरादतायिनः गाण्डीवमुक्ते विशिखे रूपाहरे त्वाक्रम्ययुसनास्य सिदगदपुत्रा इति प्रियाम्बलविचित्रजल्पे सा सान्त्वयित्वा च्युतमित्रसूतः अन्वाद्रवदंशितुग्रधन्वा कपिध्वजो गुरुपुत्रमुत्थेन तमापतन्तं सर्वलक्ष्यदूरात् कुमारोद्विग्नमनार्थेन पराद्रवत् प्राणपरीप्सुहृदयां यावद्गृहं रुद्रभयायतारकः यदा शर्मात्मानमैक्षतश्रान्तवाजिनम् आश्रम भ्रमशिरो मेने आत्मत्राणं द्विजातुजम् अथोपासुरस्य सलिले सन्ददे तत्समाहितं जाननुपसंहारं प्राणकृच्छरूपस्थिते ततः प्रादुष्कृतं तेजा प्रचण्डं सर्वतो दिशं प्राणापद्मविप्रेत्य विष्णुं जिष्णुरुवाचः अर्जुन उवाच कृष्ण कृष्ण महाभाग भक्तानामभयं करातुमेको दह्यमानानामवर्गोऽसि संसृते त्वमादिपुरुषा साक्षादीश्वरा प्रकृते परा मायां विदुषि चिच्छक्ता कैवल्यस्थित्यात्मनि सायव जीवलोकस्य मायां मोहिते सा विधत्ते स्वेन वीरेण श्रेयो धर्मादिलक्षणम् तया तथायं चावतारस्ते भुवभावदेशीया स्वानां चानन्यभावानमनुध्यानाय च स्कृता किमिदं सुकृतो वेति देवदेव न विद्मेहं सर्वतोमुखमायाति तेजा परं दारुणम् श्रीभगवानुवाच वेत्थेदं द्रोणपुत्रस्य ब्रह्मस्त्रं प्रदर्शितं नैवासो वेदसंहारं प्राणबाधोपस्थिते न स्यान्यतमं किञ्चिदस्त्रं प्रत्यवकर्षणं जहस्रतेजोन्नद्धोम् अस्रज्ञहस्रतेजसा सोऽतुवाच श्रुत्वा भगवता प्रोक्तं फल्गुणपर्वीरः सुनिष्ठापस्तं परिक्रम्य ब्रह्मसन्ददे संहत्यान्नन्योभ्यो तेजसे सरसंवृतयागतरोदशेखं च व्यग्रधात्यर्थवन्निवत् दृष्ट्वा सतेजसुद्यो श्रीलोकान् प्रदहन्महत् दह्यमाना प्रजा सर्वा सावर्तकं वंशत प्रजोपुलवमालक्ष्य लोक व्यतिकरं च तम् मतं च वासुदेवस्य सञ्जहारार्जुनोदयं ततः आसादतर्षा दारुणं गौतमीसुतं भावन्तमर्षतामाश्रय पशूं रश्मिया यथा शिवरायनिशन्तं दाम्ना बद्धारितुं बलात्रः प्राहार्जुन प्रगुप्त भगवानम्बुजेक्षणा मेनं पार्थः सीतातं ब्रह्मबन्धुमं जहि यो सर्वनागसुतानवधि ऋषिबालकान् मत्तं प्रमत्तमनुमत्तं सुप्तं बालं श्रियं जडं प्रापन्नं वीरतं भीतं नैरिपुं हन्ति धर्मवित् स्वप्राणानि यपरप्राणै प्राकृष्णात्यघृणकला तद्वदस्तस्य हि श्रेयो यतोषाद्यद्भक्मां प्रतिश्रुतं च भक्ता पश्चाल्लैः शृणुतुम् अहारिष्ये शिरस्तस्य यस्ते मालिनीपुत्रः तदसौ वध्यतां पाप आत्तायात्मबन्धुः भर्तुश्च विप्रियं वीर कृत्वानुकूलपासनः एवं परीक्षिता धर्म पार्थ कृष्णेन चोदिता नेच धन्तु गुरुसुतं निदप्यात्महनं महान् अथोपेत्य सो शिबिरं गोविन्द प्रियसार्थेन वेदयन्तं प्रियाय शोचं त्यात्मजानतां तया हृतं पशुवत्पाशबद्धं वाङ्मुखं कर्मजुगुप्सितेन निरीक्ष्य कृष्णापकृतं गुरुसुतं वामस्वभावा कृपया ननाम च उवाच चाह सन्तस्य बन्धनालयनं सतीमुच्यतामुच्यतामेष ब्राह्मणो नितरां गुरुः सारहस्य धनुर्वेद सविसर्गोक्तसंयमाश्रुग्रामश्च भक्ता शिक्षितो यदनुग्रहात् सायश भगवान् द्रोण प्रजारूपेण वर्तते तस्यात्मनो वर्गपतन्यास्ते नानुगादवीरसुकृति तद्धर्मज्ञ महाभाग भववीर्गौरवकुलं वृजनाथ दधति प्राप्तं पूज्यं बन्धवीक्षस मारोदिदस्य जननी गौतमीपतिदेवता यथाहमृतवत्सावतारो ओदम्यश्रुमुखी मुहुः यै कोपितं ब्रह्मकलं राजन्यैर्कृतात्मभिः
तत्कुलं प्रत्यहत्याशु सानुबद्धं सुचर्पितं सूतुवाच धर्मं न्यायं सकरुणं निर्विलेकं समं महत् राजा धर्मसुतो राज्ञा प्रत्यनन्दद्वचो द्विजान् नकुलाय सहदेवश्च युयुधानाय धनञ्जय भगवान् देवकी पुत्रो ये चामे यश्च योषिता तत्राहमर्षितो धीमस्तस्य श्रेयाङ्गदास्मिताय न भर्तुर्नाकुलश्चर्थे योहन शुद्धशिशुर्वृथा निशम्य भीमगदितं द्रौपद्याश्चतुर्भुजा लोक्यवदनं सख्यवृद्माः सन्निव श्रीभगवानुवाच ब्रह्मबन्धुर्न हन्तव्या तताय बदार्हणां मयो वो भेमाम्नाथ परिपाहिं शासनं कुरु प्रतिसुतं सत्यं यत्तत् साम्प्रत्याप्रतां प्रियं च भीमसेनस्य पाञ्चल्यमहिमेव च सूतुवाच अर्जुन सहसाज्ञाय हरिर्हातमथांसिनां मणिं जहार मूर्धन्यं द्विजस्य सह मूर्धजम् वेमुञ्चरशनाबद्धं बालहत्याहतप्रभां तेजसा मणिनाहीनं शिविरानिर्यापतं वपनं द्रविणादानं स्थाननिर्यापनं तथा एषि ब्रह्मबन्धूनां वधो नामस्तिदेहिका पुत्रशोकातुरा सर्वे पाण्डवा सह कृष्णया स्वानामृतानां यत्कृत्यं चक्रुर्निर्हरणादिकम् ॐ नमो भगवते वासुदेवाय सच्चिदानन्दरूपाय विश्वपत्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। सूत उवाच अथ सम्परेतानां स्वानामृतमिच्छतां दातुं स कृष्णगङ्गायां पुरस्कृते ये श्रिया ते नियोदकं सर्वे विलोक्य च वृषं पुनः हरिपादा विरजा कूपसृज्जले तत्रासीनं कृपति धृतराष्ट्रं सहनुजं गान्धारी पुत्रशोकार्ता पृथां कृष्णां च माधव शान्त्यामासमुनिविर हतबन्धुं सुचर्पितां भूतेषु कालस्य गतिं दार्शन्यप्रतिक्रियां साधित्वा जातशुक्र स्वराजं पितृहृतं धापित्वा सतो राज्ञा गचस्पर्शशतायुषा याजित्वा सुमेघस्तं त्रिभिरुक्तं कल्पके तदयशः पावनं दीक्षु शतमन्योरिवातनाथ आमन्त्र पाण्डुपुत्राश्च शैन्यो वद्धं संयुता द्वैपायनादिविद्रे पूजिते प्रतिपूजिताः गन्तुं कृतमतिर्ब्रह्मणं द्वारकामृतमास्तैम् उपलेभे विधावन्तीम् उत्तरां दहभिबलाम् पाहि पाहि महायोगी देवदेव जगत्पते नान्यं तद्भयं पश्ये यत्र मृत्युः परस्परम् अभिद्रव्यमामीश शरस्पत्ताय सूर्यो कामं दहतुमाम्नाथ मामे गर्भो निपातताम् सूत उवाच उपाधारय वचस्तस्य भगवान् भक्तवत्सला पाण्डवं निदं कर्तुं द्रोणेरस्त्रं रुद्धत करेवातं निःश्रेष्ठ पाण्डवा पञ्चसायकान् आत्माभिमुखं देवतान् अक्षसरान्यपादनो व्यसनं भिक्षुकर्तेषाम् अनन्ये विषयात्मना सुदर्शनेन स्वाश्रयेण स्वानां रक्षामिदर्भिवम् कान्तासहस्रभूतानाम् आत्मा योगेश्वरो हरि संवायाग्रहं कर्म वैराट्यं कृतं तवे यदप्यस्रं ब्रह्मश्रं समोघं च प्रतिक्रियां वैष्णवं तेजासद शंशाम्यदमिन्दुभवां मामस्मयत्वाश्चर्यं सर्वाश्चर्यमेच्युते यायं मायादेव सुदत्तवत्तदेहन्तजा ब्रह्मतेजो विनिर्मुक्ते आत्मते सह कृष्णया प्रयाणाभिमुखं कृष्णविद्माः प्रथा सती। कुन्त्योवाच नमस्ते पुरुषं त्वादमीश्वरं प्रकृते परम् आलक्ष्यं सर्वभूतानामन्तर्बहिर्वस्थितं मायाजवनिकाचन्नम् अज्ञाधक्षेमभ्यं जरक्ष्यसे मूर्तिशां नटो नाट्यधरो यथा तथा परमहंसानां मुनीनामलात्मनां भक्तियोगविधानार्थं कथं पश्येमि श्रिया कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजाग्रे यथा ऋषिकेश फलेन देवकी कंसेन रुद्धातिचुरं सुचर्पिता विमोचिता हंसहात्मजा विहोत्वेव नाथेन मुहुर्विपद्गणां विशाल महाने पुरुषा दर्शनात् सत्सभायां वनवास पृच्छते मृगे मृगेनेकमहार्थासनो द्रोण्यास्मृतास्महरे
विपदाय संतुलश तत्र तत्र जगद्गुरु भक्तो दर्शनम यस्याद पुनर्भव दर्शनम जन्मेश्वर शुक्त श्री वीरेन्द्रमान मदकुमान नेवत्य विधातुं वै त्वां किंचन गोचरम नमो किंचन वित्ताय निवृत्त गुणवृत्ते आत्मा रामाय शांताय कैवल्य पते नमः मन्ये त्वां कालमीशानामनादि निधनं विमं समं चरन्तं सर्वत्र भूतानां जन्मिथः कलिः नैवेद्य कश्चित् भगवच्चिकीर्षितं तवेहमानशरणां विडम्बनं न यस्य कश्चित् दयितोऽस्ति करेचिद् द्वेषेऽस्ति यस्मिन् विश्वामतिर्नृणां जन्म कर्म च विश्वात्मना यस्या कर्तुरात्मना प्रियं ऋषिर्षियादस्तु तदन्त विडम्बनं गोप्याददे त्वयि कृतागसीदां ताव याते दशाश्रुकलिलाञ्जन सम्भ्रमाक्षं वक्त्रं निनीय भयभावने आश्रितस्य सामा विमोहित वीरपि यद्विवेति वसुदेवस्य देवक्यां जातकोऽभ्यगात् अजस्रमस्य श्रीमते विधाय च सुरदिशां भारावतारणानने भुवनाविवोदधौ सीदत्या धूरिभारेण यातो हात्मा भुवार्थिताः भवेऽस्मिन् दृश्यमानानां विद्याकामकर्मभिः श्रवणस्मरणराणि करिष्यामीति केचन शृण्वन्ति गायन्ति गृह्णन्ति वीक्षन्ति स्मरन्ति नन्दन्ति तवेहितं जना ता एव पश्यन्ति चिरेण तावकं भवप्रवाहो परमं पदाम्बुजम् आप्याद्यनस्तं सकृते हितं प्रभो जिहाससि सुश्रुतौ जीविना येषां न चाननभक्तः पदाम्बुजा परायणं राजसुदोहितासां केवयं नाम रूपं यदुवि सह पाण्डवा भक्तो दर्शनं जनेः ऋषिकाणां निवेशितु नेयं शोभिष्यति तत्र यथेदानीं गदाधर त्वत्पदैरञ्चिता भाति स्वालक्ष्यविलक्षिते इमे जनपदा स्मृता स्वपक्वोषविदीर्धा वनाद्रिर्धन्वन्तो हेधन्ते तद्वीक्षिते अथ विश्वेषु विश्वात्मं विश्वमूर्तेः सुतेषु स्नेहपाशविमुञ्चिन्ति दृढं पाण्डुसुविश्वसु त्वयि मे नन्यविषयामतिर्मधुपते स्कृता रतिर्मधुवहता गङ्गे वोघमुदन्वती श्री कृष्ण कृष्ण सखवृष्ण ऋषवाणी ध्रुवराजन्यवंशगणानपवर्गवीर्य गोविंद गोविंद सुरार्ति हरावतार योगेश्वराखिल गुरु भगवन् नमस्ते सूतुवाच वृद्धेत्थं कर्मदे परिणमुताखिलोदया मन्दं जहास वैकुण्ठं मोहे निर्माया तां वाढमित्यपामन्त्र्य प्रविश्य गजसावहम् श्रियश्च स्वपरं यस्य प्रेम्णा राज्ञा निवर्तिता व्यासादेश्वरे यागे कृष्णेन अद्भुतकर्मणा प्रतिबोधितोऽप्यतिहासे नाबुद्धितुश्चर्पिता आह राजा धर्मसता चिन्त्यं सुहृदाम्बुधं प्राकृतेनात्मना विप्रा स्नेहमोहवशं गतः अहो मे पश्यता ज्ञानं हृदि अहो मे पश्यता ज्ञानं हृदि रूढदुरात्मनः पारकस्यैव देहस्य बहवो मोक्षोऽनिहता बालद्विजसुहृन्मित्र पितृभ्रातृगुरुद्वान् नैमेष्यान्यव्यामोक्षोऽपि वर्षाऋताऋते नैनो राजा प्रजाभक्तो धर्मयुद्धे वधो दिशा वेति मे न तु बोधाय कल्पते च कल्पते शासनं च श्रीणां मदबन्धूनां दोहो यो सा विहुतिता करमभिर्बहमेधीर्नाहं कल्पो विपोहितम् यथा पंक्तिं पंकं वा सूर्या वा सुराकृतं भूतत्यां तथैवेकां न यज्ञैर्मष्टमर्हति ॐ नमो भगवते वासुदेवाय श्रीनारायणार्पणमस्तु। सूतुवाच इति भीता प्रजादुहा सर्वधर्मविवस्या ततो विनशनं प्रागा यत्र देवव्रतोपतत् तदा ते भ्रातरा सर्वे सादस्वेश्वरभूषिते अनुगच्छन् रथैर्विप्रा व्यासधौमादय सता भगवान् विप्रशे रथेन स धनञ्जया स तेभ्या रोचते निपाटवेर
दृष्ट्वा निपततं भूम दिव्याच्युतमिवाम्बरं प्रणेमुं पाण्डवा भीष्मं सानुगा सह चक्रिणा तत्र ब्रह्मस्या सर्वे देवस्यश्च सत्त्वा राजस्यश्च तत्रासं द्रष्टुं भर्तपुङ्गवम् पर्वतो नारदो धौम्यो भगवान् वादरायण बृहदश्व भरद्वाजा सशिष्यो रेणुकासुता विशिष्ट इन्द्र प्रवदस्तुतो वृत्समदोषिता कक्षीवान् गोत्वमोत्रिश्च कौशिको सुदर्शना अन्य च मुनियो ब्रह्मराता अदेवमला शिष्यैरुपेता जगुं कश्यपाङ्गिरसादया तान् समेतान् महाभागान् उपलभ्य विशुद्धमान् पूजयामास धर्मज्ञौ देशकाल विभाविता कृष्णं च तत्प्रभावज्ञा सीनं जगदीश्वरं हृदयस्थं पूजयामास मायोपातविग्रहम् पाण्डुपुत्रान् पासीनान् प्रश्रय प्रेमसङ्गतान् अभ्यचष्टान् रागन्धैरत्रिभूतेन चक्षुषा अहो कष्टम् अहो न्यायं ययूयं धर्मनन्दना जीवी तुम नरहृदयज्येष्ठं विप्रधर्माच्युताश्रया संसिते तीर्थे पाण्डव प्रथा बाल प्रजावधू युष्मत्कृते बहुं क्लेशान् प्राप्ता द्रौपदी बहु सर्वं कालकृतं मन्ये भक्तां च जलप्रियं सकलो यद्वशेनोको वायुर्युद्धनावली यत्र धर्मस्थो राजा गदापाणिर्विकोदरा कृष्णो श्रीगाण्डीवं चापं सहृत्य कृष्णो स्तुतो विपन् न्यायस्य करिचिद् राजकुमार वेदः विदर्शितं यद्विजिज्ञासया युक्ता मुह्यन्ति कवयोभिः तस्मादिदं देवतन्त्रं व्यवस्य भर्तर्षिवा तस्य अनुभितो नाथ पाहि प्रजाप्रभो एष वै भगवान् साक्षादाद्यो नारायण पुमान् मोहन्मायया लोकं गूढश्चत्ति विष्णुषु अस्यानुभावं भगवान् वेदगुह्यतमं शिवा देवर्षि नारद साक्षात् भगवान् कपिलो नृपः यं मन्यसे मातुलेयं प्रियमित्रं सुरेत्तमम् अकरो सचिवं दूतं सौहृदादवसारथिम् सर्वात्मया सम्पृशो हृदयस्य नहन्कृते तत्कृतं अतिवैषम्यं निर्वध्यस्य न क्वचित् तथाप्यनेकान्तभक्तेषु पश्य भूपानुकम्पितं जन्मेषु प्रीता साक्षात् कृष्णो दर्शनमागतः भक्तावेश्यमनो यस्मिन् वाचा जन्नां कीर्तयन् तयन्कुलेवरं योगी मुच्यते कामकर्मभिः सदैव देवो भगवान् प्रतीक्षताम् कलेवरं यावदिदं हिनोम्यहं प्रसन्नः सारुणोचनो लसन्मुखाम्बुजो ध्यानपतश्चतुर्भुजः सूत उवाच युधिष्ठिरतुदाकर्ण्य श्यामं शतकन्दया पृच्छन्ति विधां धर्मान् विष्णुनां विष्णुवताम् पुरुषस्वभावविहितान् यथा वर्ण यथा श्रमम् वैराग्यरागोपाधिना मामनातो विलक्षणं दान धर्मान् राजधर्मान् मोक्षधर्मान् विभागशास्त्री धर्मान् भगवद्धर्मान् समास व्यासयोगतः धर्मार्थ काम मोक्षस्य सहयोपायं यथा मुने नानाख्याने इतिहासेषु वर्णयामास प्रकृतः धर्म प्रवर्तस्य सकाला प्रतिपत्तिता यो योगिना छन्दवृत्तिर्वाञ्छितस्तुत्तरायण तदोत्समित्यग्र सहस्रनिर्विमुक्त संगम आदिपुरुषे कृष्णे लसन्तीतपटैः चतुर्भुजे पुरः स्थिते मीलितभृगुधारयन् विशुद्धे आधारणे आहता शिवा तदेक्षवासुमतायुधात्मा निवृत्त सर्वेन्द्रवृत्तिभिः प्रमातुष्टावजन्यं विसृजन् जनार्दनम् भीष्मुवाच इतिमगिरुकल्पितां कृष्णा भगवते सात्वत्वं वै विमुनि स्वसुखमुपगते कर्य क्वचिद् विहर्तुं प्राकृतिमुपेयुषि यद्भवप्रवाह त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं ददाने बपुरलककुलावृताननवजं विजयसखिरतिरस्तुते नवद्या युधितुर्गरजोऽपि धूम्रविश्वकच लुलितश्रमवारयालङ्कृतासे मम निशित शरीरे विविद्यमान त्वचे विलसत्कचेस्तु तृष्णयात्मा सपदे सखिवचो निशम्य मध्ये निपरयो बलिवरथं निवेश्य स्थितवती परसैनिकायुरक्षणा हृतवती पार्थ सखैरतिर्ममास्तु अव्यवहितप्रतनामुखं निरीक्ष्य स्वजनपदादिविमुखस्य दोषबुद्ध्या कुमतिर्महेर्दातं विप्रियायश्च ऋणरति परमस्य तस्य मेस्तु
एवं निगमोपहाय मत्प्रतिज्ञानृतमधिकर्तुं वक्रतो रथस्थाधृतरथ चरणोभ्यचलद गुहरेर्वहन्तुमिमं गतोत्तरीय क्षितिविशिखहतो विशीर्णदंसा शतज परिप्लुत आततायिनो मे प्रसभं भविष्यसात्मपदार्थं स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथ कुटुंब आततोत्रे धृत है रश्मि तश्रियक्षणीय भगवती रतिरस्म में मुमूर्षोर्जुमी निरीक्षिकता हता गता स्वरूपम ललित गति विलास वरुभास प्रणय निरीक्षण कल्पितो रुमाना कृतमनुकृतवत्यमदांधा प्रकृतिम गमन किलयस्य वोपवद्धा मुनिगण निपवर्य सकुलैर्ता सरसि युधिष्ठिर राजसूय ऐशाम् अर्हण मतवेदीक्षिणीयो मम कृषि गोचरेशिया विरात्मां सोतु तमेवमहमजं शरीरभाजां हृदि हृदि धीष्टिताकल्पितानां प्रतिदृश्यमेवनेक धार्कमेकं संधिगतोऽस्मि विधूतवेदमोहा सोतुवाच कृष्ण एवं भगवती मनोभावदृष्टिविद्यात्मनावेश्य सौतः स्वस्पारमन् सम्पद्यमानमाज्ञाय भीष्मं ब्रह्मणि निष्कले सर्वे बहुवस्ते तूष्णीं वयासिर्दिनाते तत्र दन्दुभेवने दुर्देवमान नववादिता स संसु साधु राज्ञा खातपेतु पुष्पवृष्ट्याम् तस्य निर्हरणादीनि सम्प्रेतस्य भार्गवायुधिष्ठिरकारित्वा मुहूर्त दुःखितो भवत तुष्टुर्मुनियो हृष्टा कृष्णं तद्गुहेनाम्बि ततस्ते कृष्णहृदया स्वाश्रमान् प्रयेयुपुना ततो युधिष्ठिरो गत्वा स कृष्णं गजावहं पितरं सान्त्वयामास गान्धारीं च तपस्विनीं पेत्राचार्यतो राजा वासुदेवानुमोदितं चकार राज्यं धर्मेण पितृपेतामहं विभुम् ओम नमो भगवते वासुदेवाय श्रीबालकृष्णार्पणमस्तु ईश्वर परमा कृष्ण सच्चिदानंद विग्रह ओम नमो भगवते वासुदेवाय शौनकुवाच हत्वा सरिक्तस्पृद्धयाततायनो युधिष्ठिरो धर्मभृतां वरिष्ठा सानुजे प्रत्यवृद्धभोजन कथं प्रवृत्तः किं कालशीततः सूतुवाच वंशं पुनर्वंशदावर्णनिरहितं सरोहित्वा भवावनोहरि निवेशि अत्वा निजराज्येश्वरो युधिष्ठिरं प्रीतमना बभूवः निशम्य भीष्मोक्त अथा च वक्तं प्रवृत्तविज्ञानविधूत विभ्रमाश शासकामिन्द्रियवाजिताश्रया परिद्यपान्तमनुजानुवर्तिने कामं ववर्ष पर्जन्य सर्वकाम ददामहि शिशिचुष्मा प्रजां गावा पयशोधस्मृतिर्मुदा नद्या समुद्रा गिर्या सावनस्मृतिविरुदा वलन्ते श्रेया सर्वा काममनुवृतोस्तस्य वै नाद्यो व्याधया क्लेशा देवभूतात्महेत्वा जातशत्रा भवन् जन्तुनावराकिकरहिचित् उषित्वा हस्तिनापुरे माशं कतिपयानहरे सुहृदां च विशोकाय स्वस्युष्टिप्रिय काम्या मन्त्रचाभ्यनुज्ञाता परिष्वज्या विवादितम् आरुरोहर्धं कश्चन त्रिष्वक्तो विवादिता सुभद्रा द्रौपदी कुन्ती वीरा ततनया तथा गान्धारी धृतराष्ट्रश्च युधिष्ठिरो गौतमो यमो वृकोदरश्च धौम्यश्च श्रियो मृतसुतादया नैषेहिरेर्मुहन्तो विरहं शार्ङ्गधन्वने सत्सङ्गान्मत्तसङ्गो हातुनो सत्यवदा कीर्तमानं विश्वजस्य सकृदा कर्णलोचनं तस्मिन्नस्त्रिया पार्थ सहरेर्विरह कथं दर्शन स्पर्श संलाप शयनासन भोजने सर्वे ते निमिषे रक्षे स्तमनो द्रुतचेतसा भिक्षन्ता स्नेह संबंधा विचेतुस्तत्र नैर्विदुर्गलद्वास्तुमोत्कण्ठया देवती सुतिं निर्यात्यागारं भद्रमिति स्याद्बन्धवस्विया मृदङ्गि शङ्ख भैरश्च वीणा प्रमुखो मुखा धनुर्यानक घण्टादय नेतुर्दुन्दुभेस्तदां प्रसाद शिखरारूढ़ा गुरुनारोदिदृक्ष्या बद्रकुसुमे कृष्णं प्रेम लीला संरक्षणा शितात् पत्रं जग्राह मुक्तादां विभूषितं रत्नदण्डं गुडाकेशं प्रियप्रियतमस्य उद्धव सात्विकश्चैव व्यञ्जने परमाद्भुते कीर्यमाणः तस्मै रेजे मधुपतिं आश्रयन्ता शिशा सत्याः तत्र तत्र विजयिता नानुरूपानुरूपा च निर्गुणस्य गुणात्मना नम्यमासीत्
सुतसाम कौरवेन्द्रपुर श्रीणाम सर्वश्रुति मनोहर श्रियाचु सावैकलायं पुरुषा पुरातनो एक आशीर विशेषयात्मनि अग्रे गुणे जगदात्मनि सुरे निमीलितात्मन निशिसप्त सत्पुरुषो सैव भूयो निजवीर चोदितां सुजीव मायां प्रकृतिं सुश्री कृष्णम् अनाम रूपात्म रूपनामनि विधित्समानो न सुसार शास्त्रकृत सावायं यत्पा अधमात्र सूर्योदितेन्द्रिया निर्दित मातुरीश्वना पश्यन्ति भक्तिं कलितामलात्मना ननवेश सत्वं परिमाष्टुमर्हति सावायं सक्षरमुगीत सुत्कथो वेदेश गुह्यवादिनी या एकेश्वर जगदात्मीलया सृजत्यवत्ति न तत्र संजते सदा धर्मतमोधियो निपाजीवन्ति तत्रेषि सत्वतः किलम् धत्ते भगं सत्यमृतं दयां यशो भवाय रूपाणि दद्दे जुगे जुगे अहो अलम श्लाघ्यतमं यदहो कुलम् अहो अलम पुण्यतमं मधोर्गुणम् यदेश पुंसां विश्वा श्रियापति सुजन्मना चक्रमेण चान्तति अहो वत स्वजसस्करि तस्करि कुशस्थले पुण्यजसस्करि भवा पश्यन्ति नित्यं यदनु गृहीत्सितं श्रुतावलोकं सततिं सृजत् प्रजाम् नूनं व्रतस्नान होता दिनेश्वरा समार्चितो हर्ष गृहीत पाणी में पिबत्तिया सख्यधरामृतं मुहुर प्रजस्रियाश्रम मुहुर जिदाशया या वीर शुल्केन हिता स्वयंवरे प्रमथ्य चैद्य प्रमुखान हि सुषुम्ना प्रदुम्न सांबाम सतादयो परा याश्चाहिता भूम बधे सहस्रशः एतः परं श्रीस्त्वं पास्तपेशलं निरास्त सौम्यं वत्साधु प्रवते यासां गृहत पुष्करलोचना पतिर्जात्वेत्याहति गृहति स्पृशन् एवं विधा गदन्ति नाम सागिरा प्रियोषितां निरीक्षणेनां घीनन्दन सस्मितेन यो हरि अजात शत्रुप्रतां गोपिताय मधुदिशा परिभैषिता स्नेहा प्रयायुक्त चतुरङ्गणि आत दूरगता शौर्य कौरवान विरहातुना सन्निवर्त दृढ़ं स्निग्ध प्रयास नगरी प्रिय गुरु जांगल पांचाल शिवसेना सुजाननां ब्रह्मवत् कुरुक्षेत्रं तस्यां सत्सुतानतं मरु धर्ममति क्रम्य सोवीरा वीर्यो परा नर्तान भागवोपा गा श्रांत बाहो मनाग्भिरु तत्र तत्र तेर हरि प्रत्युदितारण सायं भेजे संपश्चात् द्रविष्टोगां गतस्पदा ओम नमो भगवते वासुदेवाय ओम श्री नारायणाय नमः श्री बालकृष्णार्पणमस्तु सूत उवाच अनर्थान् सौव्रज स्ववृद्धान् जलसपदास्कान् दधमो धर्मरं तेषां विषादं शमयन्निव साहुत्यकाशे धवलोदरोदरोप्यौरुक्रमस्य दर्शोणशोणिमा दाध्यमानकरकञ्ज सम्पुटे यथावलिखण्डे कलहं सूक्ष्मः तमपसृत्य निर्दं जगद्भयावहम् प्रतुर्दतायो प्रजा सर्वा भर्तृ दर्शनलालसा तत्रोपनीतवलयो रवेर्दीप्तविवादितः आत्मा रामं निजलाभेन नित्यदा प्रत्युत्कुर्मुखाप्रोच हर्षगदगदया गिरा कीर्तनं सरं सुहृद मावितारं निवारभूता नतास्मतेनाथ सदाग्रिपङ्कजम् वेरिञ्च वैरिञ्च सुविद्रवन्दितं परायणं श्रीहेच्छतां परं न यत्र काला प्रभवेत् पराप्रभु भवाय नस्मं भविष्यमानमेव माता च सुहृद पतिपिता त्वं सद्गुरुर्न परमं च देवतं यस्यान्मृत्य कृत्स्नं भूमिमा अहो सनाता भक्ता सुयद्वयं प्रविष्टपान्मुखि दूरदर्शनं प्रेमास्मृतिसृग्ध निरीक्षणार्णं पश्येम रूपं तव सर्वशोभगं जरहं भुजाक्षाप्सार भो भवान् कुरुन् मधुन्वात सुहृददृक्ष्या तत्रापि कोटिप्रतिमाशनं भवेत् रविविनाक्षणो रिवनस्तवाच्युताम् इति चोदीरिता वाचा प्रधानां भक्तवत्सला शृण्वानुग्रहं दृष्ट्या वीतन्वन् प्राविशत्पुरीं मधु भोजदाशारः ककुरान्धकवृष्णिभिरातं तुल्यबलयुक्तं नागैर्भगवतीमिवाम् सर्वतो सर्वविवाह पुण्यं वृक्षं ताश्रमे उद्यानो पुरनारामे वृतपद्माकरं श्रियं गोपुरद्वारमार्गेषु कृतकोटितोरणं चित्रध्वजपताकाग्रे हन्ता प्रतिहता कृपां सम्मार्जितमहामार्गरथ्यापणकचत्वरा
सिक्तां गंगजले रुक्तां फलपुष्पाक्षतांकुरे द्वारे द्वारे ग्रहाणां तद्दद्याक्षतफलक्षुभिलङ्कृतां पूर्णकुम्भे धूपदीपिकैः निशम्य कृष्णमायन्तं वसुदेव महात्मा क्रूरश्च प्रसेनश्च रामश्च धृतविक्रमा प्रद्युम्नश्चारुदेष्टश्च साम्बो जाम्बतीसुता प्रहर्षवेगो श्रवशितशयनासन भोजना वारणेन्द्रं पुरस्कृत्य ब्राह्मणैः सुमङ्गले शङ्खदूरे निनादेन ब्रह्मोषेण चादिता प्रत्युज्जगमुरतेरिष्टा प्रणयागतसाधुता वाल्मुख्या च ससूयानिर्तत् शिनोसुकालसत्कुण्डलनिर्वात कपोलवदनश्रिया नटनर्तकगन्धर्वासुतमागतुन्दिना गायन्ती चोत्तमश्लोकचरितान्यदृतानि च भगवान् तत्रबन्धूनां पुराणामनुवर्तिना यथा विद्याप्रसङ्गम्य सर्वेषां मानमादने प्रहवाभिवादनाश्लेष करस्पर्श स्मृतेक्षणे आश्वास्य चाशपाके वयोवरेश्चाभिमते विभुन् स्वयं च गुरुभिर्विप्रे साधारे स्थविरेऽपि आशीर्विद्यमानोन्ने वन्दे चाविशत्पुरम् राजमार्गे गते कृष्णे द्वारकाया कुलश्रिया हर्मण्यारुर्विप्र तादीक्षणा महोत्सवा नित्यं निरीक्ष्यमाणानां यद्पि द्वारकोपसान् नैवेद्यन्ति दृशा श्रियो धामङ्गमच्युतं श्रियो निवासो यस्योरापानपात्रमुखदृशां बहवो लोकपालानां सारङ्गानां पदाम्बुजम् शतात्पत्रव्यजनैर्पुरस्कृतं प्रसमुनवर्षे अधिवर्षितापथि विषङ्गवासा वनमालया विमोधनो नितार्कोडुपचापवेदिते प्रविष्टस्तु गृहमित्र परिष्वक्ता समात्रिवी भवन्ते शिरसा सप्त देवकी प्रमुखाम्दां तापुत्रलङ्कमारोप्य स्नेहशिल्प्योदरा हर्षविरुतात्माना शिशिश्चूर्णेत्रजले अथ विश्वस्वरभवनं सर्वकामनन्दनं प्रसादा यत्र पत्नीनां सहस्राणि च षोडश पतन्यपतिं प्रोष्य गृहानुपागतं विलोकसञ्जातमनो महोत्सवा ऊतस्तारा सहसा नाशयाशाकं गतिर्व्रीडितलोचनानना तमात्म ये दृष्टि निरन्तरात्मना ग्रन्थभावा परिजय गिरे पतिं विरुद्ध माप्यास्रवदाम्बोजनेत्रिवर्विलज्जतीनां भृगुवरेव्यक्रव्यां यदप्यसुपार्श्वतोरोहगता सुखापि तस्याङ्ग्रिजुवं नमं नमं पदे पदे काविर्भेति यत्पदाचलाभ्य श्रीनजाति करेजन् एव निपानां शितिभारजनानाम् अक्षुमणिभिः प्रवृत्त तेजसां विधाय भैरव सुसना ओजकारणं मिथो वधेनयो परतो विराजितान् सायशलोकस्मिन् तीर्णं समाय रेने श्रीरत्नकूटस्व भगवान् प्राकृतो यथा उद्दाम भावकृष्णां बलगुहास ब्रीडावलोक निहितो मदनो पियासां सम्मोहे चापं जहात प्रमदोत्तमास्य यस्येन्द्रियं विमदितं कुहकेर्नशेकुः तामया मन्नते लोको हरसङ्गमपि सङ्गिनात्मोपैनमन्यं व्यापृतवानं यतो बुधः एतदनीशस्य प्राकृतस्थोऽपि तद्गुणे नैयुजते सदा पुंस्तेन यथा बुद्धि तदा श्रिया तं मे निरेबलामूढः श्रेणं चामृतमदः प्रमाणविदो भर्तुरेश्वर मतेव यथा ॐ नमो भगवते वासुदेवाय श्रीकृष्णाय अर्पणमस्तु शौनकुवाच अश्वत्थामनोपसृष्टेन ब्रह्मशिष्णोर्तेजसा उत्तरायतो गर्वैश्यना जीविता पुनः तस्य जन्महाबुद्धे कर्माणि च महात्मना निधनं च जते वासी प्रेत्य गतवान् यथा तदिदं श्रोतुमिच्छामि गदितुं यदि मन्यसे ब्रूहि न श्रद्धानानां यस्य ज्ञानमदासुका सूतुवाच पिप्पलधर्मराज पितृवदनज्ञ प्रजा निष्प्रया सर्वकामे मे कृष्णपादाब्जसेवया सम्पदा कृतो विप्रा महिषी भ्रातरं महि जम्बूदीपाधिपत्यं च सशस्त्रिदिवङ्गतः किं ते कामसुस्परः मुकुन्दं मनसोदजाधिजन्मरुदराज्ञा श्रीतस्य जतेन्द्रे मातृद्रवगतो वीरसः सदा भृगुनन्दने ददर्शपुरुषं कश्चित् दह्यमानो सतेजसा आमुष्टमात्रममलं स्फुरतपुरटमौलिनम् आपिच्च दर्शनं श्यामं तडितवाससमुच्युतं श्रीमदीर्घचतुर्बाहुं तप्तकाञ्चनकुण्डलं शतजाक्षं गदापाणिमात्मनः सर्वतो दिशं परिभ्रमन्कमलकाभ्यां ब्राह्मणं ददामो असत्ते स्वगदया निहारविन्दोपतिः विधमन्तं सन्निकर्षे परीक्षितकायत्यसौ विधोय तन्मे आत्मा भगवान् धर्म भूभिभु विष्णो दुष्मास्य तत्रैव
ततः सर्वोदर को सानुकूल गृह दे जगे वंशितराय पांडर भूया पांडुर्गोत्सा तस्य पित्मना राजा विप्रधोमय कृपादेवी जातकं कारयामास वाचित्वा प्रमंगलम् हरिण्यगामहि ब्राह्मणस्त्याश्वान विप्रतिर्वरम् राधा स्वर्णं च विप्रेभ्यः प्रजातीर्थे सतीर्थविता तमुच्य ब्राह्मणा तुष्टा राजानग्रश्रयावतम् एषस्मिन् प्रजा तत्तु करुणापूर्ववर्षवा देवानां प्रतिघातेन शुक्ले संस्थामुखेजसि रातो वोनुग्रहार्थाय विष्णुना प्रविष्णुवान् तस्मात् नाम्ना विष्णुरात् इति लोके बृहत्सेवा भविष्यति न संदेहो महाभागवतो महायुधिष्ठिरोवाच अपेशवैश्यः राजसे पुण्यश्लोकान् महात्मान् वर्तिता सूर्यस्य साधुवादेन सत्तमा ब्राह्मणोचो पार्थप्रजापिता साक्षात् यक्षवान् पूर्वमानवा ब्रह्मण्ये सत्यसन्धश्च रामोदा सत्यर्यथा एष दाता शरण्यश्च यथा होशी निराशिभिः यशो वितरिता स्वानां दोषन्ति विजज्वानां धन्विनाम अग्रणीरेश तुल्यश्चर्दनेव देवो हुता शिवदन्धश्च समुद्रे विदुस्तरः मृगेन्द्रेव विक्रान्तो निशेभिर्वाणिवत् तीक्ष्णो वसुधेवासो सहिष्णुः पितराभिवन् पितामहसमसाम्य प्रसादे गिरिशोपमय आश्रया सर्वभूतानां यथा देवोर्माश्रया सर्वसद्गुणमाहात्म्येष कृष्णमनुमृतैरन्ति देवी गोदारो याति धार्मिकः धृत्यावलिसुना कृष्णे प्रह्लादिव सद्गृह अहर्तैषोऽश्वमेघानां वृद्धानां कृपास्कः राजर्षीणां जनिता शास्त्रात्मपथगामिनां निगृहीता कलेश भुवो धर्मस्य कारणां तक्षकादात्मनो मृत्युं दिजपुत्रोपसर्जिजात् प्रप्रतसत्यमुत्सङ्गपदमहरे जिज्ञासितमथातम्यो मुनिर्व्याससुतादसो हितेदुटिपुरुङ्गायं जासध्यापको इति रागोपादिश्य विप्रा जातकोविदा लब्धौ कुचितया सर्वे प्रतिजग्मुः सुखाग्रहान् साय श्लोकविख्याता प्रेक्षित इति यत्प्रभो गर्भदृष्टमनुध्यायन् प्रेक्षेत नरेश्विवा सराजपुत्रोपकृते आशु शुक्लकोडपा आपूर्यमाण पितृभिः काष्ठाभिरिवसंभं यक्षमाणोऽश्वमेघेन ज्ञातिद्रोहजिहास्या राजा लब्धधनो दग्ध्वा नेत्रकर्दण्डयो तद्विप्रेतमानस्य भ्रातरो चित्तोदिता धनं प्रहीनमाजन्मोदित्यां ऋषिभूरिशय तेन संवृत संभालं लब्धकामो दिदिकिरय बाजी मेघे श्रीर्भीतो यज्ञे संजलितहरिम् आदतो भगवानाग्र्य जाजित्वा दुजेन पौवास्पतिजन्मासानं सुहृदाद्दिकाम्यं ततो राज्ञाभ्यनुज्ञाता कृष्णया सह बन्धुभिः एव दावतीन्द्रमन साधनोभिर्वृते ॐ नमो भगवते वासुदेवाय सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय नमः। सूत उवाच विग्रहतीर्थयात्रायां मैत्रेदात्मनो गतिं ज्ञात्वा कालहस्तिनापुरं तत्रावाप्तवीक्षितः यावत् कृतवान् कृष्णान् शब्दाकोशार्वाकर्ता जाते भक्तिर्गोविन्दे तेभ्यः च प्रणामः तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सानुजा धृतराष्ट्रो युयुश्च सुमूत शार्दूतकृता गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चौतराकृते अन्यराजामया पाण्डवो ज्ञात्या सहस्रता श्रियां प्रत्युजगं प्रहर्षेण प्राणं तन्विभागतं भीमसंगम्य विधिवत् कृष्णप्राविवादनेन मृत्युप्रेमवास्तवं बृहत्कण्ठकातरारा अजातमर्ह्य चक्रे कृतासन परिग्रहं तं भुक्तवं तमासीनं विश्रान्तं सुखमासने प्रश्रयावृतो राजा प्राह तेषां च शृण्वताम् युधिष्ठिरुवाच अपि समर्थनो युष्मत् पक्षछाया समेधितां विपदगुणां विशालं अन्यादमोचिता यस्मात्रिकां युधिष्ठिरुवाच अपि समर्थनो युष्मत् पक्षछाया समेधितां विपदगुणां विशालं अनग्नेर्मोचिता यस्मात्रिका कया वृद्ध्या वर्तितं वश्चरद्विष्टिमण्डलं तीर्थानि क्षेत्रमुख्यानि सेवितानि भूतले भवद्विधा भगवता तीर्थीभूता स्वयं विभवं तीर्थी कुर्वन्ति तीर्थानि
वा कृष्णदेवता दृष्टा श्रुता वा यद्वा स्वप्नयसुकुमासते इत्युक्तो धर्मराजेन सर्वं तत् संवर्णतम् यथानुभूतं क्रमशो विना यदुपलक्ष्यं नरम प्रियं दुर्विषं नृणां स्वयं उपस्थितां नावेदत सकर्णो दुःखितां द्रष्टुमक्षमाः कञ्चित् कालं यथा वासी सत्कृतो देववसुखं भ्रातुज्येष्ठश्रेयस्कृत सर्वेषां प्रीतिमावहन् अविप्रधर्मादण्डं यदावदकारिषु यावदधारिषु तत्त्वं शापादवर्षशतञ्जमेन युधिष्ठिरो लब्धराज्यो दृष्टा पौत्रं पुरन्दरं भ्रातृभिर्लोकपालाभिर्मुदे परयाश्रया एवं ग्रहेषु सक्तानां प्रमत्तानां तदीया अत्याक्रमदविद्या ताकालाक्रमदुस्तरे विदुरस्तदभिप्रेत्य धृतराष्ट्रं भाषण राजं निर्गम्यतां शीघ्रं पश्येदं भयमागतं प्रतिक्रियाण यस्येह कुतश्चित् गर्हिचित् प्रभुः सैव भगवान् कालः सर्वेषां न समागता येन चैव विपन्नोऽयं प्राणे प्रियतमेरपि जनः सद्युज्यते किमुतान्ये धनादिनि पुत्री भ्रातृसुहृत्पुत्रः हतस्ते तं मया आत्मा च जरयाग्रस्ता परगेहुपाससे अहो मिहीयसि जन्तुर्जीविता आसायया भगवान् भीमेनावर्जितं पिण्डमादत्ते गृहपालवत् अग्निः सृष्टो दत्ता गुरौ दारश्च दूषिता हृतं क्षेत्रं धनुर्येषां तद्दत्तेरसुभिकीयं तस्यापि तद्देहोऽयं कृपणस्य जिजीविषे प्रयत्यानिच्छतो जीर्णो जरया वाससि इव गतस्वार्थं देहं विरक्तं मुक्तबन्धना विज्ञातगतिर्जया सा वै धीरुदाहतां या स्वपात्परतो वेद जातनिर्वेदात्मवान् हृदय कृत्वा हरिदेहात् प्राकृते स नरोत्तमान् अथोदीचिं विषं जातो स्वेरज्ञातगतिर्भवान् एतोर्वाक्यप्रायसा कालः पुंसां गुणविकर्षणम् एष राजा विदुरेण प्रज्ञा चक्षुर्बोधिताद्वेदा न छित्त्वा स्वेषु स्नेहपाशान् दृढिन्नो निश्चित्रां भ्रातृ संदर्शिताद्वा पतिप्रियाङ्कं सुरस्य पुत्री पतिव्रता चारुदिनां साध्वी हिमालयं न्यस्तदण्डप्राशां मनस्विनां विद्यत सत् संप्रहार अजातशत्रुकृतमैत्रो ताग्निर्विप्रां दत्त्वा तिलको भूमिरुक्मे गृहं प्रविष्टं गुरुवन्दनायन चापश्यन् पितरो शोभनं च तत्र सञ्जयवासीनां प्राप्रच्छद्भिर्मानसाः गावलगगने त्वनस्तातो वृत्तो हीनस्य नेत्र्यो अम्बा च हरिपुत्राता पितृव्यातो गतः सुधापि मया कृत प्रज्ञहतबन्धुः सुभार्य आसं सुमानाय शमनं गङ्गायां दृष्टोपतन् पितृप्रते पाण्डव सर्वान् सुहृदाय शिशुनः आरक्षितां यस्यता पितृव्यपोगतावितां सुवाच कृपया स्नेहवैक्लव्यासुतो विरहकर्षिताम् आत्मेश्वरं चक्षाणो न प्रत्याहता विमृज्या श्रीपाणिभ्यां वेष्टम्यात्ममात्मनम् अजाशत्रं प्रत्युच्चे प्रभुपादानुस्मरन् संजय उवाच नाहं वेदव्यवसितं पितरो वैकुलनन्दनाय गान्धार्या वा महाबाहो मूषितोऽस्मि महात्मे अथ जगां भगवान् नारदः सहितं गुरुप्रथिताय विवाद्याः सानुजोभ्यर्चननिवा युधिष्ठिर उवाच नाहं वेदगति पितरो भगवन् क्व गताविताय अम्बावाहपुत्रा कागता च तपस्विनी कर्णधारे वा पारे भगवान् पारदर्शिकाथा भवास्य भगवान् नारदं मुनिसत्तमा महाकञ्चन सुचो राजन्यदीश्वर वशं जगत् लोका सपालयस्य वहन्ति विशितुं सयुनक्ति भूतानि स एव वियुनक्ति च यथा गावो नसी प्रोता तन्त्यां भद्रा सुधां वाक्तन्त्यां नामनिर्बद्धा वहन्ति वनविशितुं यथा क्रीडोपस्कराणां सियोगविग मा विहज्या क्रीडितुं स्यातां तथैवेशेच्छयान्नां जनमन्यसे ध्रुवं लोकं ध्रुवं वानचोभ्यं सर्वथा हीनशोच्यते स्नेहादन्यात्रिमोहजा तस्माद्विहं वैक्लव्यमज्ञानं कृतमात्मना कथं तु नाथा कृपणा वर्तेरनवनमाश्रितां कालकर्म गुणाधीनो देहो एवं पंचभौतिका कथं मन्यास्तु गोपायत सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानां पदानि चतुष्पदां फल्गुनी तत्र महतां जीवो जीवस्य जीवनं तदिदं
निष्पादितं देवकृत्यमशेषं प्रतीक्षते तावद्योजं वीक्षितं भवे यावदेश्वर धृतराष्ट्रस्य भ्राता गन्धारय च सुवारया दक्षिणेन हिंवता ऋषीणामाश्रमं गतां श्रोतोभिः सप्तभिर्यावैश्वर धुनि सप्तदा सप्तानां प्रीतेनां सत्स्रोतः विचक्षते सुना आत्मानुसरणं तस्मिन् हुत्वा जागरणं यथा विधिः भक्षशान्तात्मा शास्त्रे विदितेषणा जितासमजितस्वस प्रत्यय हृदयशिवेन्द्रिया हरिभावनया हृदय स्वस्तमङ्गलाय विज्ञानात् विसंयोज्य क्षेत्रके प्रविलाप्ततं ब्रह्मण्यात्माधारे घटाम्बरे ध्वस्तमाय दर्पो निरुद्धकर्णाशया निवर्तिता किलास्ति स्थाणुर्वाचलः तस्यान्तरायमेवावस्यान्नस्ताकृतकर्मणः सहवाद्यतमराजन् पर्ता पञ्चमे सति स्वं च भस्मी भविष्यति दहमाने विनिर्दे पत्नी पत्नी चौटदे वही सीता पति साधुतामग्नि मनवेक्षिणी वेदुरस्तुतराश्चर्यं निशम्य कृनन्दन हर्षशोकजता तस्मात् गन्ता तीर्थनिषेवकाय तत्त्वा तारोहद् स्वर्गं नारदय सहितं युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहासच ॐ नमो भगवते वासुदेवाय सूतुवाच सम्प्रस्थिते द्वारकायां विष्णुं बन्धुदृक्षया जातं च पुण्यश्लोकस्य कृष्णस्य च उच्चेष्टितं पीताकपचिन्मा स तदा नायातो अर्जुनः ददर्श घोररूपाणि निमित्तानि कृत्वा व्यतीता कतिचन मासास्तदा नायाततो अर्जुनः ददर्श घोररूपाणि निमित्तानि कृत्वा कालस्य च गतिं रौद्रां विपर्यस्तु धर्मिणा पापीयसङ्गिणां वार्ता क्रोधलोभान्वितात्मनां यः प्रायव्यर्थं शठमिश्रं च सौहृदं पितृ मातृ श्रीभ्रातृ दम्पतीनां च कर्तनं निमित्तानित्यरिष्टानि काले त्वनुमतेनां लोभाद्धर्मप्रकृतिं दृष्टो वाचानुजन्मिपा युधिष्ठिर्वाच सम्प्रेषितो द्वारकायां विष्णुर्बन्धुदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य विचेष्टितं गता सप्ताहनामासा भीमसेनतवानुजानायातिकस्य वा हेतुर्नाहं वेदधनञ्जसा अपि देवेशनानिष्ठा साकारो वयम् उपस्थिता यदात्मगमाक्रीडं भगवान् श्रीक्षितिं यस्मान् सम्पदो राज्यं द्वारः प्राणः प्रजाम् आसंसपत्न विजयो लोकाश्च पश्यतुत्पाता नरव्याघ्रदिव्यान् भौमान् स्नेहिकान् दारुणाशंसतो दुराद्भयं न बुद्धिमोहनम् ऊर्वक्षिबाहुर्मयं स्वर्थं च पुनः पुनः वेपतश्चापि हृदे आराधसन्तिप्रियम् शिवोषदन्तमादित्यमभिरुद्य ननानना महामङ्गसारमेवयमभिरुद्य वीरुवा शास्ताकृतन्तिनां सभ्यं दक्षिणां पशवोः परे वाहांश्च पुरुषव्यग्रलक्ष्यैरुदितोमन् मृत्युदूतः कपोतोऽयं लोकः कम्प्यन्दना प्रत्यलोकश्च कुहवानिन्द्रो शून्यविच्युता धूम्रा दिशा परिधेया कम्पते भूसाद्रिवे निर्धातश्च महानासी साकं च स्तनतनुभिः वायुर्वाते खरस्पर्शो रत्सा विसृजस्तमा आश्रिवर्षन्ति जलदा भीभत्सा विसर्वतः सूर्यः प्रभं पश्य ग्रहमग्नं मिथो दिवि स संकुलभूतगणे ज्वलिते दिवदुर्दिशि नद्य नद्याश्च श्रुता सरांसि च मनांसि च नैदुरदगनिराज्येन कालवै किंविधासिनि न पिबन्ति स्तनं वत्सा न दुहेति न मातरः च मातरः रुदन्ता सुखागौ न ऋष्यन्ति ऋषिवावदे देवतानि रुदन्ति वा स्विदन्ति चलन्ति च इमे जनपदा ग्रामा पुरोदानाकराश्रमं भ्रष्टश्रेयो निरानन्दा किमघं दर्शयन्ति न मन्येत्रिमहोत्पाते नूनं भगवतपदे आनन्यपुरुषश्रीविरहीना भुलहतसौभगा निते चिन्तयन्तस्या मृष्टारिष्टेन चेतसा विराग्या प्रत्यागमद्ब्रह्म यदुपुरया कपिध्वजा तमापादेरणी पतितमुखाय यथा पूर्वमातरम् आदो वदनो विदुर्मुञ्चन्ता
नयनाब्धियो विलोक्योद्विग्न हृदयो वीक्षाय मनुजं विपा पृच्छति स्म सुरन्मध्ये संसारनार्देरितं युधिष्ठिरोवाच क्वचिदानन्तपर्यान् स्वजना सुखमासते मधुभोजदशाः सर्पकान्धकवृष्ण्या सूरो मातामहः क्वचित् स्वस्त्यास्ते मातुला कुशलान्यानकुण्डली सप्त स्वसारस्तन्यो मातुलान्य सास्ते शशुषा क्षेमं देवकी प्रमुखा स्वयं क्वचिद् राजा उतो जीवत्य सत्पुत्रो चानुजा हृदिका ससुतो क्रूरो जयन्तसारणय आस्ते कुशलं क्वचित् शत्रुजितादया क्वचिदास्ते सुखं भगवान् सर्वतन्त्रो प्रदमना सर्वऋषीणां सुखमास्ते महारथा गंभीरयो रुद्धो वर्धतो भगवन्तं शिशेन चारुदेशश्च सांगो जगतीसुता अन्य च काश्मी प्रवरसपुत्रा ऋषभादयान् तथैवानुचराशौरे सत्यदेवोद्धवादया सो नन्दनन्दन शिशुन्य ये चाने सप्तर्षिवा अपि स्वस्त्यासते सर्वे रामकृष्ण भुजाश्रयम् अपि सुरन्ति कुशलस्माकं भद्रसुहृदा भगवानपि गोविन्दो ब्रह्मण्यं भक्तवत्सला क्वचित् प्रेषु धर्मायां सुखमास्ते सुहृद वृता मङ्गलाय च लोकानां क्षेमाय च भवाय च अस्त्रजुक्तलाम्बोधाभाव्यो नन्तसखात्मान् यद् बाहुदण्डगुप्ताजं सहपुरे यद्वर्चिता क्रीडन्ति परमानन्दं महापौरुषिकोविव यत्पादशुश्रूषमुख्यकर्मणा सत्यादयदष्टसहस्रयोषिता निर्जत्य सङ्केतृदिशा तदा शिशोहरन्ति वज्रायुधवल्लभोचिता जबाहुदण्डाभ्यरञ्जीविनं यदु प्रवीरः कृतोभयामो अधिक्रमन्त्याङ्ग्रिविराहितामला सभां सुधर्मां सुरसप्तमोचितां क्वचित्तेनामयं तत् भ्रष्टतेजाभिभासिनी आलभमानो अज्ञाता किं चिरोषिता क्वचिन्नावृतो भावे शब्दादिर्मङ्गले न्यायदत्तमतिव्यास्याय प्रतिसुतं क्वचितं ब्राह्मणं बालं गां वृद्धं रोगिणं श्रियं शरणं कृतं सत्त्वनत्याक्षि शरणप्रदय क्वचितं नागमो गम्यां वा सत्यतां श्रियं प्राजितो वाथ भवानोत्तमेर्नाशमे पतिम् आपे सिद्धपरिभुक्तस्वतसम्भो ज्ञानवृद्धबालकान् विभूषितं कर्म किञ्चित् कृतवान् न यदक्षमं क्वचित् पृष्ठमेनाथहृदयनात्मना शून्योऽस्मि रहितो नित्यं मन्यसे तेन तनुत ॐ नमो भगवते वासुदेवाय जय जय श्रीमद्भागवते महापुराणे प्रथम स्कन्धे युधिष्ठिरदर्शनं नाम चतुर्दशा श्रीनारायणमस्तु सूतवाच एवं कृष्णसखा कृष्णं भ्राता रागया विकल्पिता नानाशङ्कास्पदं रूपं कृष्णविश्लेषकर्षिता शोकेन शुष्यवदनऋतुस्रोजहतप्रभा विभूतमेवं ध्यान शक्नोन् प्रतिभासकं कृष्णेन सहस्रवासिता पाणिना वृद्धिनेत्र्यो प्रोक्षण सुमन्नद्ध प्रणयोत्कण्ठकातरः सख्यं मे त्रीं सुहृदं च सारथ्यादिषु संस्मरणं नृपमग्रजमित्याह बाष्पगदगदया गिरा अर्जुन उवाच वञ्चितोऽहं महाराज हरिणा बन्धुरूपिणां येन मे प्रयत्नतेजो देवविस्मापनं वहन् यस्य क्षणवियोगेन लोको प्रियदर्शनं उक्तेन रहितो एष मृत्तिका प्रोच्यते यथा यत् संश्रयादृप्तगेहोपागतानां राज्ञां स्वयंवरमुखे स्मरदुर्मदानां तेजोहृतं खलु मया वेतस्य सन्धिकृतेन धनुषाधिगता च कृष्णा या सन्निधावहं मुखाण्डवमगने दामेन्द्र च साम्रगणं तरसा विजित्य लब्धा सभामैक्यताद्भुतशिल्पमाया देवयोहरन्पतिरघुरिमद्धरेते यत्तेजसा निक्षिरामहृन्महन्मुखार्थे आरोनजस्तवागजाजुसप्तवीर्या तेनाहिता प्रमथनात्मकाय भूपा यन्मोचसा तदनेयन्बलिमद्धरेते पतन्यास्तधाविमखकृलिप्तमहाभिषेका श्लाघिष्टचारुकवलं कित्वे सुहायं श्रेष्ठं विकीर्य पदयो पतिताश्रमो
मुख्या यतश्रियो कृतः ते श्रीमुक्तकेशः यो नो जगोपवनमेत्य दुरन्त कृष्णा दुर्वाससौरविहिता शाकान् सृष्टिमुपभुज्य जता श्लोकिं तृप्तां वंश सलिले विमग्न संघा यतेजसात् भगवान् शूलपाणिर्विस्मापिता सगिरयो श्रमदा निजम्ने अन्ये चाहमुनेव कलेवरेण प्राप्तो महेन्द्रो मे महदासनादं तत्रैव मे वेदतो भुजदण्डयुगं गाण्डीवलक्षणमरातिवधाय देवा सेन्द्रासतायो भावितमाजमीरा तेनाहं तन्निष्ठा पुरुषेण भुन्नान् यदवादवा कुरुबलाब्धिमनन्तपारमेको रथेन तत्रेऽहं तीरसत्त्वं प्रत्याहर्तं बोधं च माया परेषां तेजास्पदं मणिमयं च हृतं शिरोभय जो भीष्मकरशल्यचतुष्मदग्रराजं न्यवररथमण्डलमण्डितासु अग्रे चरं विभूरथयूथपाला वायुर्मनसि च दृशा सयोज्याचत् यद्दोषमाप्रणीतं गुरुभीष्मकर्ण द्रोणी त्रिगर्तशलसैन्दवादिकादयस्राण्यमोघमहिमानि निरूपितानि नौपास्पशिरनिहरेर्दास्मिवासुराणि सोते वृतात्मतिनात्मदेश्वरो मे यत्पादपद्मं भवाय भजन्ति भव्या मां श्रान्तवाहमरेवरतिमोपविष्टं न प्राहरण्यं भावनिरस्तचित्तान् नर्मण्यदाररुचिरस्मितशोभितानि हे पार्थे अर्जुन सखे गुरुनन्दनेति सञ्जल्पितानि नरदेवहृदयस्पृशानि स्मर्तोरुठन्ति हृदयं मम माधवस्य सयासनात्ममे कथन भोजनादिषु व्याख्याद्वयसरितवानिति विप्रलब्धा सख्युः सखेव पितृवत् न यस्य सर्वसे महात्महितया कुमतेर्गम्ये सोऽहं निपेन्द्ररहिता पुरुषोत्तमेन सख्या प्रियेण सुहृदायतेन शून्या अनवन्योरुक्रमपरे गृहमङ्गरक्षं गोपेरसर्जरिवदेव विनर्जितोऽस्मि तद्वै धनोऽस्ति तव सर्थो हि अस्ति सोऽहं रतिपतयो यत् आनमन्ति सर्वं शनेन तद्भूतसदृशरिक्तं भस्महतं कुक्करा अधमोक्तुमिष्यामि राजस्यां कृष्णानां सुहृदां स्मृत्परे विप्रशाप विमूढानां निहन्तां मुष्टिभिर्वृथा वारुणीं मधुरां पित्वा मरोन्मथितचेतसाम् अजानता विमोर्निर्ण्यं चतुपञ्चाविशेषिता प्रायेणेतद् भगवतेश्वरस्य विचेष्टितं मिथौ ग्रन्थि भूतानि भावयन्ति च जन्मितः दुलोकसां जलजद् वनमहान्तो दक्षिणीयस्य दुर्बलां बलिनो राजन्महान्तो बलिनो मिता एवं दृष्टे यदुवीर महद्वेदितां विभु यदुभिरन्यन्यं भूभारां सञ्जारः देशकालार्थयुक्तानि यत्तथा घोषमानि च हरन्ति स्मरस्यत्तं गोविन्दाविहितानि मे एवं चिन्ततो विष्णु कृष्णपादसरोरुहं सौहृदेनातिगाढेन शान्तासिद्धिमलामतिं वासुदेवं ध्याने परिग्रहितं सा भक्त्या निर्मलिता शेषे कषायाधिष्णुर्जुन गीतं भगवता ज्ञानं यत्तत् सङ्ग्रामोदनि कालकं तमोरुद्ध पुनरुद्धशोको ब्रह्मसम्पत्त्या सञ्छिन्न लेन प्राकृत्य निर्गुण्यादिलिङ्गत्वाद संभव निशम्य भगवान् मार्ग संस्थां विलुकुलस्य च स्वपथाय मतिं चक्रे निभृतात्मा युधिष्ठिरः प्रथाप्यनुसृत्य धनञ्जयोदितं नाशं यदूनां भगवद्गतिं च ताम् एकान्तभक्त्या भगवद्गदंसे निवेशितात्मौ प्रराम संस्कृते